ॐ नमः शिवाय। शिवस्तोत्र शिवलिंगार्चन ध्यान शस्त्रेणातिशितेन तु संसारपाशविच्छेदो भवतीत्यवगम्यतां। संसारसागरे तावत् भयं भवति सर्वथा यावन्नाराधितो देवो महादेवो भव प्रभु। यस्तु देवो महादेवा सर्वदेवशिखामणि तन्नमस्मरणोद्योगेऽप्यघराशिलयो भवेत्। श्रीमहादेवनामानि स्मर्तव्यानीति यस्य तस्य पापचलाद्भीति कदापि न भविष्यति। महादेवार्चने बुद्धि तावन्नैवोपजायते यावन्नागकुलध्वान्त विलया शङ्करस्मृता। शङ्करस्मरणाकार प्रभाकार करातृते चित्तपापान्धकारस्य विलयो न भवेद्ध्रुवम्। श्रीमहादेवभक्तानां भवबन्धभयं कुतः भवस्मरणमात्रेण भवराशिर्विनश्यति। भवगाढान्धकारोऽपि महामोहप्रदः सदा तद्भक्तिभानुमालोक्य स्वत एव विनश्यति। दिवावीतनिवयत्तु वयं संसारलक्षणं तन्महेशार्चनकार सुरे दृष्टे विनश्यति।